श्रीविष्णुपञ्जरिस्तोत्रम्। हरि उवाच। प्रवक्ष्याम्यधुना हेतद्वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शनम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्य पद्मनाभ नमोऽस्तु ते। यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्मार्थ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्न ईशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोष्यं च पङ्कजम्। प्रगृह्य रक्ष मां विष्णो आग्नेयां यज्ञशूकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा। नैऋत्यां मां च रक्षस्व दिव्यमूर्तिं नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणम्। वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन। मां रक्षस्वाजितः सदा नमस्ते त्वपराजितः। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकुपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षात्यङ्गुलीषु सत्ये त्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशान्यः कात्यायन्या वृषध्वज। नाशायामास सायेन चामरान् महिषासुरं। दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रून् विजयते सदा। इति श्रीगारुडे पूर्वखण्डे प्रथमांशाख्ये आचारकाण्डे विष्णुपञ्जरस्तोत्रं नाम त्रयोदशोऽध्यायः।